ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतः कृतरात्मवान् अजः सर्वेश्वरः सिद्धिदः सिद्धि सर्वादिरच्युतः वृषाकरपरे आत्मा सर्वयोग विनिस्मृतः रुद्रो वृषरावभ्र विश्वयोनि शुचिस्रवाः अमृतः शाश्वतस्ताणुः वरारोः महातपाः लोकाध्यक्षसुराध्यक्षो सर्वाध्यक्ष कृताकृतः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट चतुर्भुजः उपेन्द्रो वामन प्रांसु अमोघ सुरुचितः अतीन्द्रियः संग्रह सर्गो रुद्रात्मा नियमो यमः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्ध्येशवपु श्रीमानमेयात्मा महादृदृक् मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यराभः सतपा पद्मनाभ प्रजापतिः गुरुर्गुरुतमो धामा सत्य सत्यपराक्रमः निमिषो निमिष स्वग्रे वाचस्पतिरुदारदी आवर्तो निवृत्तात्मा समृत संप्रवर्धनः अह संवर्तको हनिरनिलो धरणीधरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्युतिः सिद्धार्थ सिद्ध संकल्प सिद्ध सिद्ध सदादनः धनधान्यकरीं सिद्धिं श्रेण सौम्य शुभप्रदां नृपवेश्मकथानन्दां वरलक्ष्मीं वस्तुप्रदां विष्णुपक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसनीं देवीं सर्वोपद्निवारणीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् मुकुन्दम् आकेकरस्रकनैकपद्मनेत्रं भूत्ये भवेन्न भुजङ्गशयाङ्गनायाः काळाम्बुदालितोरस्कैटभारे धाराधरे स्मृत्यातिदङ्गने वा मातुस्तमस्य गतां महनीयमूर्तिः भद्राणि मे दिशुभार्गवनन्दनायाः बाह्वान्तरे मुरचितश्रुतकौस्तुभेयां हारावळीभरणीलय्यभावति कामप्रदा भगवतो निकटाक्षमालां कल्याणमावहतु मे कमलालयायाः प्राप्तं प्रथमं तदुकल्प्रभावात् माङ्गल्यभाषिमतु मादनी मन्मदेदा मया पदेदहमन्तरीक्षणार्थं मदालसं च मकरालकन्यकायां दद्यादयानपुनो द्रविणाम्बुदारम् अस्मिन्न किञ्च विशङ्कशुचो विषण्णे दुष्कर्मकर्मपनीयचिराय दूरं नारायणपरिगिणी नयनाम्बवाहः इष्टाभिशिष्टमयोदयादयार्था दृष्ट्या स्त्रिविष्टपदं सुलभं लभन्ते सूक्ष्मरूपधरिसिंहिकाव विकटरूपधरिरङ्कचवार भीमरूपधरिरसुरसंहारे रामचंद्र के काज सवरारे सहस्रवदना तुमरसगावै असकहि श्रीपति कंठलगावै सनकानिक ब्रह्मादि मुनीषा नारद शारद सहित अहिसा
తుంభరో మంత్ర విభీషణమానాలంకేశ్వర వై సభజగజాన యుగ సహస్రయోజన పరభాను లీల్యోత హి మద్రఫలజాను బ్రహ్మోద్గీత మెరుముకుమాయి జాతిదాన